श्री वाराही नमोस्तु नमोऽस्तु वाराही जयैकारस्वरूपिनी जपित्वा भूमिरूपेण नमो भगवतः प्रिये जयक्रोडास्तु वाराही देवि त्वां च नमाम्यहम् जय वाराहि विश्वेसि नमः विश्वसिवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमः स्तम्भे त्वाम् जृम्बे जृम्बिनि ते नमः वृन्धे रुन्दिनि वन्दे त्वाम् नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषाम् सर्वकामप्रदे नमः बाह्वास्तम्बकरी वन्दे चित्तस्तम्भि ते नमः चक्षुस्तम्भिनि त्वाम् मुख्या स्तम्भिनी नमो नमः जगत्स्तम्भिनि वन्दे त्वाम् जिह्वा स्तम्भनकारिणि स्तम्भनम् कुरु शत्रूणाम् कुरु मे शत्रुनासनम् शीघ्रम् वस्यञ्च कुरुते योग्ने वाचात्मके नमः तचतुष्टयरूपे त्वाम् शरणं सर्वदा भजे होमात्मके पट्रूपेण जयाध्यानके शिवे देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं नमस्तुभ्यम् नमस्तुभ्यं नमो नमः इदमाध्यानस्तोत्रम् सर्वपापविनाशनम् पटेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तदा लभन्ते शत्रुवो नाशम् दुःखरोगापमृत्यवः महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात् न भयम् विद्यते क्वापि सर्वदा विजयो भवेत् अभीष्टार्धाल्लभे सर्वान् शरीरे संवयः